गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम ओम ओम। ओके, सो अत्र अग्निब्राह्मणयोः सृष्टिः मंत्रः षष्ठमन्त्रः पठितः, ततः परं भाष्यं पठनीयं। स पठावः। एवं स प्रजापतिः जगदिदं मिथुनात्मकं सृष्ट्वा, कदा पूर्वं मनुशतरूपाभ्यां मिथुनात्मकम् इत्युक्ते मिथुनमित्युक्ते दम्पतीरूपं, सर्वप्राणिनाम् आदिदम्पतिं सृष्ट्वा परमात्मा सर्वप्राणिनाम् आदिदम्पतेः मूलदम्पतिः। सी सतु मूलदंपति मनुशतरूप मनुष्यरूपौ न भवतः, मनुशतरूपौ न मनुष्यरूपौ, मनुशतरूपे न मनुष्यरूपे, किंतु मनुष्यस्यापि पूर्वरूपम्। अतएव मनुष्यस्यापि पूर्वमित्युक्ते को अर्थः? पूर्वमित्युक्ते आधुनिक भाषायां यथा कालक्रमः दृश्यते तथा कालक्रमो न मन्तव्यः, कालक्रमो न मन्तव्यः। किन्तु कथं? स्त्री जाति मात्रं, सर्वप्राणिनां स्त्री जाति, न तु मनुष्य स्त्री जाति। स्त्री तत्वं पुरुषतत्वम्, आदौ पुरुषतत्वं स्त्रीतत्वम् आसीत्, स्त्रीपं तत्वं। तत् स्त्रीपं तत्वमेव एव मनुष्य दंपति सर्वप्राणि दंपति रूपेण जाता। तत् सर्वप्राणिनां मूलदंपति रूपः, न तत् मनुष्यरूपः। मनुष्यतरूप मनुष्यरूपे न भवतः। पश्य। अनन्तरम् एवं सर्व मिथुनम्, अतएव एतत् मिथुनम् उच्यते। मिथुनसृष्टेरनन्तरं ब्राह्मणादिवर्णनियन्त्रीः देवताः, अनन्तरं देवता सृष्टिः। आदौ प्राणिसृष्टिः, अनन्तरं देवता सृष्टिः। देवता का? सर्ववर्णानां रक्षकः पोषकः देवता। देवता इति परमात्मनः एव शक्तिविशेषाः। ताः आराध्य, देवान् आराध्य मनुष्याः स्वकीय इष्टकामान् प्राप्नुवन्ति, इष्टकामान् प्राप्नुवन्ति, अभीष्टकामान् प्राप्नुवन्ति। देवान् भावयतादेन ते देवा भावयन्तु वः, परस्परं भावयन्तः श्रेयः परम् अवाप्स्यत इति गीतायां तृतीयाध्याये उक्तं। देवानाम् आराधनेन देवाः स्वकीय अभीष्टं पूरयन्ति, अभीष्टं साधयन्ति। तथा अत्र उच्यते ब्राह्मणादिवर्णनियन्त्रीः, ब्राह्मणादिवर्णानां नियन्त्राः देवाः। नियन्त्रीः इति नियन्त्रीः देवताः, द्वितीय बहुवचनं। नदी नद्यौ नद्यः, नदीं नद्यौ नदीः, नियन्त्री नियन्त्र्यौ नियन्त्र्यः, नियन्त्र्यं नियन्त्र्यौ नियन्त्रीः, द्वितीय बहुवचनं। देवताः अपि द्वितीय बहुवचनं। अंद्रे देवान्, नियंत्रून् देवान् इत्यर्थः। अतः नियंत्रून् देवान् अंद्रे सर्व ब्राह्मणादि वर्णानां नियंत्रून्। अत्र पश्य, सी वर्णाः देवैः नियन्त्र्यन्ते। इदु मुख्य विषय नोडि। वर्णाः न तु स्वतन्त्राः, सर्वेषां वर्णानां नियमाः सन्ति। स्वकीय धर्मः आचरितव्यः। स्वकीय धर्माचरणेन देवाः सहकुर्वन्ति, साहाय्यी भवन्ति, फलं च ददति। उल्लङ्घने दण्डमपि ददति, पापमपि ददति। अतएव देवतादि ब्राह्मणादि वर्णनियन्त्रीः देवताः। सो वर्णानां नियन्तृत्वेन उच्यते अत्र देवाः। सिसृक्षुः तान् देवान् स्रष्टुमिच्छुः आदौ अथ इति आदौ मंत्रे अंत्रे अस्ति किम्? अथ इति शब्दः मन्त्रगतः शब्दः। अथेत्यभ्यमन्थत् स्रष्टुम् इच्छया आदौ अथ कुत्र अस्ति? अथ
अथेति अथेति शब्दद्वयम् अभिनय प्रदर्शनार्थम अथेति इति शब्दद्वयम् इति वक्तव्यम्। अष्टि प्रकोष्ठे अस्ति किम्? सत्यं ಯಾಕಂದರೆ ಅಥ ಇತಿ ಈ ಎರಡು ಶಬ್ದಗಳು ಅಥ ಇತಿ ಎಂಬ ಈ ಎರಡು ಶಬ್ದಗಳು ಅಥ ಇತಿ ಇತಿ ಶಬ್ದದ್ವಯಂ ಅಭಿನಯ ಪ್ರದರ್ಶನಾರ್ಥಂ ಅಥ ಇತಿ ಅಂದರೆ ಅಥ ಇತಿ ಅನಂತರಂ ಇತಿ ಅಂದರೆ ಏವಂ ಏತದನಂತರಂ ಏವಂ ಇತಿ ಅಭಿನಯಂ ಅಂದರೆ ಇದಾದ ನಂತರ ಎಂದು ಒಂದು ಸೂಕ್ಷ್ಮತೆಯ ಪಿನ್ ಪಾಯಿಂಟಿಂಗ್ ಅಭಿನಯ ಇತ್ಯುಕ್ತೆ ಪಿನ್ ಪಾಯಿಂಟಿಂಗ್ ಅಭಿನಯ ಪ್ರದರ್ಶನಾರ್ಥಂ ಅಂದರೆ ಅನೇನ ಪ್ರಕಾರೇಣ ಓಹೋ ಅಥ ಇತಿ ಇತ್ಯುಕ್ತೆ ಮುಖಾತ್ ಜಾತಂ ಖಲು ತತ್ ಮುಖಸ್ಯ ಪ್ರದರ್ಶನಾರ್ಥಂ ಅಥ ಇತಿ ಏವಂ ಏವಂ ಏವಮಿತಿ ಹಸ್ತಂ ಅಂಗುಲೀ ಮುಖೇ ಸಂಸ್ಥಾಪ್ಯ ಮುಖೇ ನಿಧಾಯ ಘರ್ಷಣಂ ಕರೋತಿ ಘರ್ಷಣಂ ಕರೋತಿ ಏನ ಘರ್ಷಣೇನ ಮುಖಾತ್ ಬ್ರಾಹ್ಮಣಾದಯೋ ಜಾತಾಃ ಇತಿ ಅನೇನ ಪ್ರಕಾರೇಣ ಮುಖೇ ಹಸ್ತೌ ಪ್ರಕ್ಷಿಪ್ಯ ಅಭ್ಯಮಂಥತ್ అంటే అథ ఇతి అంటే ఏవం అభ్యమంతనం కృతవాన్ ఏవం ఇతి ఇత్యుక్తే ఏవం అథ ఇత్యుక్తే అనంతరం ఏవం ಹೀಗ ನೋಡು ಎಂದು ಇತಿ ದರ್ಶನಾಯ ಏವಂ ಕರೋಮಿ ಪಶ್ಯ ಇತಿ ಏವಂ ಇತಿ ಏವಂ ಅಭ್ಯಮಂಥತ್ ಆಭಿಮುಖ್ಯೇನ ಮಂಥನಂ ಅಕರೋತ್ ಮಂಥ ಧಾತು ಉಕ್ತಂ ಮಯ ನೋಕ್ತಂ ಐ ಥಿಂಕ್ ಮಂಥ ಧಾತು ಮಥಿ ಹಸ ಮಥಿ ಹಿಂಸಾ ಸಂಕ್ಲೇಶನಯೋ ಮಥ ಇತ್ಯುಕ್ತೆ ಹಿಂಸಾ ಸಂಕ್ಲೇಶನಯೋ ಹಿಂಸಾ ಇತ್ಯುಕ್ತೆ ಮರ್ದನಂ ದಟ್ ಮಥ ಶಬ್ದೇನ ಮಥನಂ ಕರೋತಿ ಇತ್ಯುಕ್ತೆ ಮರ್ದನಂ ಕರೋತಿ ಪೀಡಯತಿ ಚ ಮರ್ದನಂ ಕರೋತಿ ಯಥಾ ಸಮುದ್ರ ಮಂಥನಂ ಕಿಮುಚ್ಯತೆ ದಧಿಮಂಥನಂ ದಧಿಮಂಥನೇನ ತಕ್ರಮುತ್ಪದ್ಯತೆ ಏವಂ ದಧಿಮಂಥನಮಿತ್ಯುಕ್ತೆ ಮರ್ದನಂ ಭವತಿ ಪೀಡನಮಿತ್ಯುಕ್ತೆ ದುಃಖದಾನಂ ದುಃಖಪ್ರದಾನಮಪಿ ಭವತಿ ಸಂಕ್ಲೇಶನಮಿತಿ ಸಂಕ್ಲೇಶನಂ ಅಂದರೆ ಒಬ್ಬನಿಗೆ ಪೀಡಾಪ್ರದಾನಂ ಏಕಃ ಮಂಥನಮಿತಿ ಮರ್ದನಮಿತಿ ಏಕಃ ಅರ್ಥಃ ಮರ್ದನ ಹಿಂಸಾ ಶಬ್ದಸ್ಯ ಅರ್ಥಃ ಮರ್ದನಂ ಸಂಕ್ಲೇಶನಂ ಮರ್ದನ ಸಂಕ್ಲೇಶನಯೋ ಅಥವಾ ಹಿಂಸಾ ಸಂಕ್ಲೇಶನಯೋ ಮಥಿ ಅತ್ರ ಪ್ರಥಮ ಧಾತು ಪ್ರಥಮಗಣಸ್ಯೈವ ಪರಸ್ಮೈಪದ ಧಾತು ತತ್ರ ನಕಾರಃ ಕಿಮುಚ್ಯತೆ ನಕಾರಸ್ಯ ಆಗಮೋ ಭವತಿ ಅತएव ಮಥಿ ಧಾತು ಬಿಕಮ್ಸ್ ಮಂಥ ಭವತಿ ಅನಂತರಂ ಮಥ್ನಾತಿ ಭವತಿ ಮಂಥತಿ ಮಥ್ನಾತಿ ಇನ್ನೊಂದು ರೂಪ ಇದೆಪ್ಪ ಎರಡು ಇದೆ ಮಥಿ ಎನ್ನುವುದು ಪ್ರಥಮಗಣ ಮಥಿ ಪ್ರಥಮಗಣ ಹಿಂಸಾ ಸಂಕ್ಲೇಶನಯೋ ಮಂಥತಿ ಭವತಿ ಮಂಥತಿ ದ್ವಿತೀಯಂ ಮಥೆ ವಿಲೋಡನೆ ಇದು ನವಮಗಣ ಮಥೆ ವಿಲೋಡನೆ ಮಥ್ನಾತಿ ಅನ್ಯೋಪಿ ಧಾತು ವಿಲೋಡನಂ ಮಥೆ ವಿಲೋಡನೆ ವಿಲೋಡನಂ ಇತ್ಯುಕ್ತೆ ಚರ್ನಿಂಗ್ एव अत्र तु प्रथमदि हिंसा एव चर्निंग नास्ति विलोडनं नास्ति विलोडनम् अत्र द्वितीयार्थे एवम् अस्तु अत्र मथनम् आभिमुख्येन मन्थनम् अकरोत् स मुखं हस्ताभ्यां मथित्वा तनकें भवति मुखाच्च योनेः ಅಂದರೆ ಮುಖಾಚ್ಚ ಹಸ್ತಾಭ್ಯಾಂ ಯೋನೇಃ ಮುಖರೂಪ ಹಸ್ತಾಭ್ಯಾಂ ಯೋನೇಃ ಯೋನಿಭ್ಯಾಂ ಅಂದರೆ ಉಭಾಭ್ಯಾಂ ಯೋನಿಭ್ಯಾಂ ಅರ್ಥಃ ಯೋನಿಭ್ಯಾಂ ಅಗ್ನಿಂ ಅಸೃಜತ್ ಅಗ್ನಿಕಃ ಬ್ರಾಹ್ಮಣ ಜಾತೇರನುಗ್ರಹ ಕರ್ತಾರಂ
अग्निं ब्राह्मणादिवर्णानां नियन्तारम् इति अवोचत्। कथं नियमयति? अग्निपूजां कुर्वन्ति ब्राह्मणाः, अग्निहोत्रं कुर्वन्ति। अग्नि सर्वदेवतात्मकः, अत एव अग्नि उत्पत्तेरनन्तरमेव अग्निहोत्रं ब्राह्मणाः कुर्वन्ति। ब्राह्मण इत्युक्ते द्विजाः। द्विजाः साक्षात् अग्निहोत्रं कुर्वन्ति, शूद्राः दूरतः तत् अग्निहोत्रे श्रद्धाभक्त्या भागं वहन्ति, सहायमाचरन्ति। अत्र द्विजाः साक्षात् कुर्वन्ति। यथा आधुनिक उत्सवे प्रधानमन्त्री तत् किमुच्यते पताकम् आरोहयति तदा अन्येपि तद् द्रष्टुं तत्र उपविशन्ति। सर्वैरपि कर्तव्यमित्युक्ते सर्वस्य एकैकं पताकं दत्वा कार्यते किम्? एकः करोति, अन्ये तत् पश्यन्ति। तथैव द्विजाः यज्ञं कुर्वन्ति, अन्ये तत् यज्ञे भागं वहन्ति दूरतः सेवाकरणेन। विविधपदार्थानां साहाय्यकरणेन किमुच्यते क्षीरादिप्रदानेन। क्षीरादिप्रदानं बैटरी इस् रन्निंग लो। क्षीरादिप्रदानेन ಇನ್ನೊಂದು किमुच्यते ಅಂದರೆ ಯಜ್ಞಾರ್ಥಂ विविधरूपेण साहाय्यम् आचरन्ति। अन्ते यज्ञसामग्रीसङ्ग्रहे, यज्ञकर्तृब्राह्मणानां वस्त्रभोजनादिदानेन एवं विविधरूपेण साहाय्यम् आचरन्ति, सेवां कुर्वन्ति। यथा गृहे गृहस्वामी पूजां करोति, पत्नी पुत्रादयः अपि तदङ्गभूता भवन्ति, तत्र सेवां कुर्वन्ति, तेन तत्फलम् एतेभ्योऽपि आयाति। तथैव मुख्यः प्रतिनिधित्वेन द्विजाः यज्ञं कुर्वन्ति, सर्वेषां प्रतिनिधित्वेन। मुख्यतया ब्राह्मणः अथवा द्विजाः सर्वलोकानां प्रतिनिधित्वेन यज्ञम् आचरन्ति। ई प्रतिनिधिभावं त्यक्त्वा येषु दिनेषु मन्यन्ते यदि ब्राह्मणाः एव किमर्थं यज्ञं कुर्वन्ति, अस्माभिः सर्वैरपि कार्यं, किन्तु ते तु प्रतिनिधयः युष्माकं सर्वेषां ते प्रतिनिधयः। अत एव तस्य फलं तवापि भवति। ते मन्यन्ते न, अस्माकम् अन्यायो जातः, वयं च वञ्चिताः, यज्ञात् वञ्चिताः, अस्माकम् अधिकारो न दत्तः। अस्माकम् अधिकारमित्युक्ते हक्, रैट्, अस्माकं रैट् किमर्थं न दत्तम् एवं पश्यन्ति। ಅಂದರೆ यदा परिवारे कुटुम्बे सर्वेपि एकरूपा इति न, सर्वेपि एकीभूताः आसन्। पितरि आदरः पुत्राणां पत्नी पुत्राणाम् आसीत्। अनन्तरकाले पुत्रः मन्यते अहं पृथक् एव, अहं पूजां पृथक् करोमि, मम किमुच्यते पाकमपि पृथक् करोमि, अहं सर्वं पृथक् एव। यदा मन्यते तदा अन्यायं मन्यते। पितैव पूजां करोति, माता एव पाकं करोति, कुतो अहमपि कुर्याम्, अहं पृथक् कुर्याम् इति पूर्वकाले चिन्ता नासीत्। सर्वेपि वयम् एकपरिवारभूताः, एकपरिवारस्य अङ्गभूताः इति एकत्वम् आसीत्। यदा एकत्वबुद्धिः विघटिता, नाशिता, विच्छेदिता, अधुना तेषां द्वैरबुद्धिः, द्वेषबुद्धिरुत्पन्ना। पूर्वं समष्टिसमाजस्य एकबुद्धिरेव आसीत्। ब्राह्मणाः यज्ञं कुर्वन्ति, सर्वेषां प्रतिनिधित्वेन ते अपि फलं प्राप्नुवन्ति, तथा आसीत्। आदौ कथमासीत् चिन्तय। तत्र अन्यायो आसीत् किम्? अन्यायः नासीत्। तत्र अन्यायः आसीत् किं? नासीत्। किन्तु तत् अनवगम्य तत्र अन्यायः एव आसीत्, वयं वञ्चिताः इत्येव अर्थं कृत्वा निन्दन्ति। यदि यज्ञं कर्तुमिच्छसि कुरु, अस्माकं न द्वेषः। यदि शूद्रोपि यज्ञं कर्तुमिच्छति चेत् कुरु। किन्तु पूर्वकाले अवकाशः न दत्तः, अन्यायेनैव कादु, दुरुद्देशेनैव, दुर्बुद्ध्या एव, द्वेषेण, शूद्रेषु द्वेषेण यज्ञाय अनुमतिर्न दत्ता। यज्ञरूप पवित्रकार्यं पवित्रकर्म तैरेव अनुष्ठितं, शूद्रेभ्यो न दत्तं केवलद्वेषेणैव
येन ते नरकं गच्छेयुः स्वर्गं न गच्छेयुः द्विजाः एव स्वर्गं गच्छेयुः शूद्राः नरकं गच्छेयुः इति इच्छया यज्ञ आचरणे अस्माकम् अवकाशो न दत्तः इति यद् यम् अर्थं कुर्वन्ति स अर्थः नासीत् इत्येव उच्यते अस्माभिः। यदि येषु कालेषु यदि शूद्राः यज्ञं कर्तुम् इच्छन्ति कुर्वन्तु। सर्वैरपि यज्ञम् आचरणीयम्। अधुना कर्तुं सिद्धाः किम्? पूजाकरणे सर्वेषाम् अवकाशो अस्ति। गृहे मूर्तिं स्थापयित्वा कृष्णस्य रामस्य शिवलिङ्गादिकं वा स्थापयित्वा प्रतिदिनं पूजां कर्तुं शक्यते। शिवसहस्रनामं वा विष्णुसहस्रनामं वा पठन् अभिषेकः कर्तुं शक्यते। सर्वेषाम् अनुमतिरस्ति, तत् कुरु। यानि कर्माणि अनुमतानि सर्ववर्णानां ते नाचरन्ति, किन्तु केवलं निन्दारताः एव भवन्ति। ब्राह्मणानां निन्दारताः भवन्ति, किन्तु यस्मिन् कर्मणि अनुमतिरस्ति तानि कर्माणि आचरेत्। ಸ್ವಲ್ಪ ಪಾಠ ನಂತರ ಹೆಗ್ಡೆ ಅಂದರೆ कर्मणि अस्ति कस्य अस्ति समयः प्रतिदिवसं यज्ञकरणे पूजाकरणे यज्ञं वा कर्तुम् इच्छति चेत् कुरु। यद्यपि वेदमन्त्राः न सन्ति, अन्यमन्त्राः सन्ति, भगवद्गीतादिमन्त्राः पुराणादिमन्त्राः सन्ति, तान् मन्त्रपूर्वकं कुरु। ते नेच्छन्ति। कथञ्चित् तव निन्दाकार्यं तावदेव। निन्दाकरणे एव रताः, किन्तु अनुमतकार्येषु आचरणरताः न भवन्ति। अनुमतयज्ञाः सन्ति, तत् कुरु, ते कर्तुं नेच्छन्ति। अस्मत् मन्दिरं प्रविश्य स्वयमत्र अर्चकाः भवितुम् इच्छन्ति। पृथक् मन्दिरं निर्माय तस्य अर्चको त्वं भव इति अनुमतिर्दत्तेपि न, युष्माकं मन्दिरे एव अहं भवामि। इदेनिदु इदु आग्रहः आरोपः बलवन्तवल्लभ। इदु बलात् आरोपः एव भवति। त्वमपि स्थापय, मन्दिरं निर्माय तस्य पूजां कुरु तव। यत्र अनुमतिरस्ति अनुमतकर्माणि नाचरन्ति, किन्तु अन्य अनुमतिम् अपहर्तुम् इच्छन्ति, अन्य अधिकारम् अपहर्तुम् इच्छन्ति, तदेव दृश्यते। तदपि निन्दापूर्वकं। पूर्वं निन्दित्वा अधुना बलात् हिंसापूर्वकं बलात् तेषां कर्माणि अपहृत्य तं पीडयितुम् इच्छन्ति। इदु ई इंटर्प्रिटेशन् के नाउ विरोधः। अविद्यमानं कथम्? इंडालजिस्ट क्रिश्चियन मिशनरी जनैः एवम् अर्थः कृतः, स एव अर्थः सर्वत्र प्रसिद्धिं गतः। ओके, మరి అనంతరకాలీన ರಿಫಾರ್ಮರ್ಸ್ ಬ್ರಹ್ಮ ಸಮಾಜ, ಇನ್ನೇನೋ ಸಮಾಜ, ಆ ವಿವೇಕಾನಂದ ಸಮಾಜ ಇತ್ಯಾದಯೋ ಬಹವೋ ಸಮಾಜಾಃ ಉತ್ಪನ್ನಾಃ ಈ ಇಂಡಾಲಜಿಸ್ಟ್ಗಳ ಈ ಮಿಸ್ಇಂಟರ್ಪ್ರಿಟೇಷನ್ ಚಾಲೆಂಜ್ ಮಾಡಿದ್ದಾರಾ, ಅವರನ್ನೇ ಕನ್ಫರ್ಮ್ ಮಾಡಿದ್ದಾರೆ. ಯೆಸ್, ಬ್ರಾಹ್ಮಣಸ್ ಹ್ಯಾವ್ ಡನ್ ಇನ್ಜಸ್ಟಿಸ್ ಟು ಶೂದ್ರಾಸ್. ದಿಸ್ ಇಸ್ ವಾಟ್ ವಿವೇಕಾನಂದ ಟೋಲ್ಡ್, ಆರ್ಯ ಸಮಾಜ ಟೋಲ್ಡ್, ಬ್ರಹ್ಮ ಸಮಾಜ ಟೋಲ್ಡ್, ಆಲ್ ಸಮಾಜಸ್ ಆರ್ ರಿಪೀಟಿಂಗ್ ದಟ್. Now, are these people repeating Christian missionaries' agenda, or they are only counteracting them and explaining about this thing? If you want yajna, sarvesham asti anumatirasti. पौराणिकता येषु दिनेषु पौराणिकतान्त्रिकयज्ञाः एव बाहुल्येन प्रवर्तन्ते, कुर्यात्। पौराणिकतान्त्रिकयज्ञाः कर्तुं शक्यते, सर्वैरपि कर्तुं कुर्यात्, कुर्युः, आक्षेपो नास्ति, शास्त्रानुमतिरस्ति। किन्तु कर्तुं नेच्छन्ति, किन्तु निन्दायामेव रताः भवन्ति, निन्दायां पीडने रताः भवन्ति. ಇದು ಯಾರಿಗುಪಯೋಗ? ಇದು ಯಾರಿಗುಪಯೋಗ? ಇದು ನೋಡಿ, ಯಾರಿಗೆ ಕಂಡು ಬರ್ತಾ ಇಲ್ಲ. ಸೊ ಅತ್ರ ಪಶ್ಯ ಬ್ರಾಹ್ಮಣಜಾತೇರನುಗ್ರಹಕರ್ತಾರಂ असृजत अग्निकः ब्राह्मणजाते. ब्राह्मण इत्युक्ते यज्ञकर्तॄणाम् अनुग्रहकर्तारम् इत्युक्ते ब्राह्मणानां यज्ञं स्वीकृत्य तान् फलदानेन अनुगृह्णाति. ब्राह्मणजाते अनुग्रहकर्तारम् असृजत, सृष्टवान्
यस्मात् दाहकस्य अग्नेः योनिः एतदुभयं हस्तौ मुखं च दाहकस्य अग्नेः दाहकं दाहकः इति अग्नेः स्वभावः दाहकस्य अग्नेः योनिः का एतदुभयं हस्तौ च मुखं च दाहकस्य अग्नेः योनि इत्युक्ते कारणम् अग्निः कस्मादुत्पन्नं हस्तात् मुखाच्च किन्तु हस्तमुख ಏಕೆ ಹೇಳ್ತಾರೆ किन्तु संप्रदाये कथम अग्निरुत्पत्तिः संप्रदाय स्मरसि अरणि अरणितः उत्तरारणि अधरारणि अरणि मंथनेन अरणितः अग्निरुत्पद्यते अत्र तु हस्तं मुखं ब्रूते मुखात् हस्ताभ्यां सो योनिः एतदुभयं हस्तौ मुखं च तस्मात् उभयमप्येतत् अलोमकं तत् कारणं ब्रूते कारणमनपेक्षितं हस्तात् उत्पन्नं एतावतैव अलं तत् अलोमकम् इत्यादि किञ्चित् अनावश्यकं किञ्चित् इमुच्यते अप्रासङ्गिकम् अप्रासङ्गिकम् इत्युक्ते किञ्चित् अतिशयेन वर्णनं लौकिकविषयः अत्र तु मुखात् हस्तेन मथनेन हस्ताभ्यां मुखाच्च अग्निर्जातः एतावतैव अलम् अवशिष्टम् अनपेक्षितं तत्र मन्त्रे अस्ति इति भाष्यकारैरपि व्याख्यायते किन्तु तत् मुखहस्तौ एव मुखञ्च हस्तावेव अरणिरूपेण जातौ इति कुत्रचित् वर्णितं भवेत् येषु दिनेषु मुखहस्तः न अस्माकं मुखहस्तः विराट् रूपस्य प्रजापतेः मुखं हस्तौ एव अरणिरूपौ जातम् ಅದರಿಂದ ಅರಣಿತಃ ಅಗ್ನಿರುತ್ಪದ್ಯತೆ एवं ಇದು ಅತ್ರ ನೋಕ್ತಂ किन्तु कुत्रचित् उक्तं भवेत् आनन्दगिरिटीकायाम् उक्तं किं न स्मरामि कुत्रचित् उक्तं भवेत् सो दाहकस्य अग्नेः योनिः एतदुभयं हस्तौ मुखं च तस्मात् उभयमप्येतत् अलोमकम् उभयमिति मुखं च हस्तौ च उभयमपि अलोमकम् अलोमकमिति लोमवर्जितं किं सर्वमेव सी लोमवर्जितमित्युक्ते कुत्र सर्वत्र हस्ते लोमं किं सर्वत्र मुखे लोमवर्जितं किं न अन्तरतः एव मुखस्य अन्तरतः एव लोमवर्जितं बाह्यं लोम अस्ति किं सर्वमेव न अन्तरतः इत्युक्ते अभ्यन्तरतः इदु अनावश्यक अल्वೇ ಅಲೋಮಕಕ್ಕೆ ಇದಕ್ಕೆ ಏನು ಸಂಬಂಧ ಓಕೆ ಅಸ್ತಿ ಯೋನ್ಯ ಸಾಮಾನ್ಯಂ ಓಕೆ ಸಿ ಮುಖಮೇವ ಯೋನಿ ಇತಿ ಕಿಮರ್ಥಮುಕ್ತಂ ಯೋನಿನಾ ಸಾಮ್ಯಮಸ್ತೀತಿ ಮುಖಸ್ಯ ಯೋನಿತ್ವವರ್ಣನಂ ಮುಖಸ್ಯ ಅಗ್ನೇಃ ಯೋನಿತ್ವವರ್ಣನಂ ಕಿಂ ಇದೆಲ್ಲ ಅನಾವಶ್ಯಕಪ್ಪ ಸುಮ್ಮನೆ ಅನಾವಶ್ಯಕ ಇದು ಓಕೆ ಇದು ಏಕೆ ಅನಾವಶ್ಯಕ ಹೇಳ್ತಾ ಇದ್ದೀನಿ ಅಂದರೆ ಜನರು ಮುಖ್ಯ ವಿಷಯೇ ಏವ ಚರ್ಚಾಂ ಕುರ್ಯಾತ್ ಗೌಣ ವಿಷಯಂ पठित्वा त्यजेत् विस्तरेण तत्र व्याख्यानं न कुर्यात् अप्रासङ्गिकः अस्ति हि योन्याः सामान्यं योन्या तृतीया विभक्ति योन्या सामान्यम् उभयस्यास्य हस्तस्य मुखस्य च किम् अलोमका हि योनिरन्तरतः स्त्रीणां योनिः अन्तरतः लोमरहितः तथैव तथा ब्राह्मणोऽपि मुखादेव जज्ञे प्रजापतेः तथैव प्रजापतेः मुखात् सी मुखस्य अलोमकत्वं किमर्थमुच्यते पश्य लाजिक् पश्य तत्र अलोमकत्वं किमर्थमुच्यते मुखात् उत्पन्नम् इति वक्तव्यम् उत्पत्तिः योनितः जायते अत एव मुखं योनिवदस्तीति कथनाय अलोमकत्वमुच्यते तदनपेक्षितं मुखं योनिवद् अस्ति न वा इति अनपेक्षितं लोम अस्ति न वा इति अनपेक्षितं मुखादुत्पन्नम् एतावतैव अलम् अष्टे अल्वೇ ओके सो सी मुखात् प्रजापतेर्मुखात् यथा अग्निरुत्पन्ना तथा ब्राह्मणोऽपि उत्पन्नः अत्र पश्य ब्राह्मणाः मुखादेव उत्पद्यन्ते इति किमर्थमुच्यते कुत इति चेत् अग्निरपि प्रजापतेर्मुखादुत्पन्नः अग्निरपि प्रजापतेर्मुखादुत्पन्नः
ಬ್ರಾಹ್ಮಣೋಪಿ ಉತ್ಪನ್ನಃ ಉಭಾವಪಿ ಸಮಾನಜಾತೀಯೌ. ಬ್ರಾಹ್ಮಣಃ ಅಗ್ನಿಃ ಸಮಾನಜಾತೀಯೌ. ಬ್ರಾಹ್ಮಣೋಪಿ ಮುಖಾದೇವ ಜಜ್ಞೆ ಪ್ರಜಾಪತೆಃ. ಜಜ್ಞೆ ಇತಿ ಜಾನಾಸಿ ಜಜ್ಞೆ ಇತಿ. ಜನ ಜಾಯತೆ ಇತ್ಯಸ್ಯ ಲಿಟ್ ಲಕಾರ ರೂಪಂ. ಜಜ್ಞೆ ಜಜ್ಞಾತೆ ಜಗ್ನಿರೆ ಋಚಃ ಸಾಮಾನಿ ಜಗ್ನಿರೆ. ಜಜ್ಞೆ ಜಜ್ಞಾತೆ ಜಗ್ನಿರೆ ಜನ ಜಾಯತೆ ಇತಿ ಧಾತು. ಜನಿ ಪ್ರಾದುರ್ಭಾವೆ ಇತಿ ಚತುರ್ಥಗಣ ಆತ್ಮನೇಪದಿ. ಚತುರ್ಥಗಣ ಆತ್ಮನೇಪದಿ ಜನಿ ಪ್ರಾದುರ್ಭಾವೆ. जनी प्रादुर्भावे इति धातोः जन जायते भवति. जन इति नकारस्य लोपो भवति. जा दीर्घं भवति. जायते जायेते जायन्ते इति लट् लकाररूपम् आत्मनेपदी. तस्य लिट् लकाररूपं जज्ञे जज्ञाते जग्निरे आयतल्ल. स जग्ने प्रजापतेः तस्मात् एकयोनित्वात् ज्येष्ठेनैव अनुजः. एकयोनित्वम् अग्नेः ब्राह्मणस्य उभयोरपि एकयोनित्वात् ज्येष्ठेनैव अनुजः अनुगृह्यते अग्निना ब्राह्मणः. सी ज्येष्ठः यथा अनुजम् अनुगृह्णाति तथा अग्निः पूर्वमुत्पन्नः अनन्तरं ब्राह्मणः उत्पन्नः. अत एव ज्येष्ठभ्राता जायान् भ्राता कनीयान् भ्रातरम् अनुगृह्णाति. अग्रजः अनुजम् अनुगृह्णाति तथा ब्राह्मणम् अनुगृह्णाति अग्निना ब्राह्मणः. तस्मात् ब्राह्मणो अग्निदैवत्यो. अत एव ब्राह्मणः अग्निदैवत्यः. अग्निमेव देवतां मन्यते. अग्निदैवत्यः मुखवीर्यश्च. मुखवीर्यश्च इति श्रुतिस्मृतिसिद्धं. मुखवीर्यः इत्युक्ते मुखवीर्य ಏನರ್ಥಪ್ಪ ಕನ್ನಡ ಭಾಷೆ? ವೀರ್ಯ ಇತ್ಯುಕ್ತೆ ಶಕ್ತಿ. ವೇದಶಾಸ್ತ್ರಾದಿಗಳಿಂದ ಜೀವಿಸುವ ಸಾಮರ್ಥ್ಯ ಉಳ್ಳವನು. ಓಹೋ, ಮುಖವೀರ್ಯಶ್ಚ ಇತ್ಯುಕ್ತೆ ಅಂದರೆ ಮುಖ ಇತ್ಯುಕ್ತೆ ವೇದವ. ಪುನಃ ಪಠ. ವೇದಶಾಸ್ತ್ರಾದಿಗಳಿಂದ ಜೀವಿಸುವ ಸಾಮರ್ಥ್ಯವುಳ್ಳವನು. ವೀರ್ಯಸ್ತು ಸಾಮರ್ಥ್ಯ. ಓ ಮುಖವೇವ ವೀರ್ಯಂ ಯಸ್ಯ ಸಹ. ಮುಖಮಿತ್ಯುಕ್ತೆ ಪ್ರಜಾಪतेः ಮುಖಂ. ಪ್ರಜಾಪतेः ಮುಖಮಿತ್ಯುಕ್ತೆ ವೇದಃ. ಅಗ್ನಿವೀರ್ಯ ಹೇಳಿದರೂ ಸಾಕು. ಮುಖವೀರ್ಯ ಇತ್ಯುಕ್ತೆ ಅಗ್ನಿವೀರ್ಯ. ಅಂದರೆ ಅಗ್ನಿಪೂಜನೇನೈವ ಜೀವತಿ ಇತ್ಯರ್ಥಃ. ಅಗ್ನಿ ಇತ್ಯುಕ್ತೆ ಕೋ ಅರ್ಥಃ? ದೇವತಾ. ಅಗ್ನಿ ಅಂದರೆ ದೇವಾಃ. अनन्तरकाले देवानां पूजा स्थण्डिले भवति, जले भवति, अग्नौ भवति. अनन्तरकाले स्मृतिषु दृश्यते, पुराणेषु देवानां पूजा अग्नौ, वेदिकायां, जले च त्रिषु स्थलेषु भवति. पूर्वम् वेदे अग्निमात्रमुच्यते. अनन्तरं तत्रैव कुत्रचित् वेदेषु त्रिषु स्थानेषु देवानां पूजा भवति. येषु दिनेषु अग्नौ विरलतया क्रियते, जले क्वचित् क्रियते. किन्तु किमपि वेदिकां स्थापयित्वा तत्र मूर्तिं स्थापयित्वा पूजा क्रियते. एवं किल? वेदिका ಅಂದರೆ अग्निः, वेदिका, जलं च त्रयमप्यस्ति. मुखवीर्यश्च इति श्रुतिस्मृतिसिद्धम्. अनन्तरं ಶಿಷ್ಟದೇವತಾನಾಂ ವರ್ಣಾನಾಂ ಚ ಸರ್ಗಃ. ಸ್ವಲ್ಪ ಹೇಳೋದಾ? ಟೈಮ್ ಇದೆಯಾ? ನನಗೆ ಹೋಗಬೇಕಾ? ನಿನಗೆ ಹೋಗಬೇಕಾ? ಆಯಿತು, ನಂತರ ಮಾತು. ಇದು ಸ್ಮೃತಿಷು ಶ್ರುತಿ ಸ್ಮೃತಿ ಸಿದ್ಧಂ ಅಂತಿದ್ದಾರೆ. ಅದಕ್ಕೆ ಫುಟ್ನೋಟಲ್ಲಿ ಆಗ್ನೇಯೋ ಬ್ರಾಹ್ಮಣ ಮುಂತಾದ ಶ್ರುತಿ ಅದಕ್ಕನುಗುಣವಾಗಿರುವ